हा नील्या अन् इति वार्तिकम् नील्या इति तत्र नीलवर्णविषये वदति नील्या अन् इति तत्र किमस्ति शाकलिकः नील्या वक्तव्य इति शेषः इति वार्तिकस्य शेषार्थं वदति नील्या अन् इति वक्तव्यम् इति नील्या अन् इति वक्तव्यम् इति वार्तिकं नील्या नील्या इत्युक्ते नीलवर्णेन इति नील इति तत्र किमस्ति नील इति व्यञ्जनद्रव्यविशेषः नीली इति शब्दः नीली नीली इति रञ्जनद्रव्यं नीली इति रञ्जनद्रव्यं नीली शब्दात् रक्तम् इत्यर्थे नीली शब्दात् तेन रक्तम् इत्यर्थे किं भवति अन् इति प्रत्ययः भवति अन् प्रत्ययः भवति अन् प्रत्ययः भवति तर्हि नीली अ नकारस्य लोपः नीली अ नीली अ नकारस्य लोपः अत्र नित्य नित्य कित् किमपि नास्ति इति कृत्वा आदिवृद्धिविषयः नास्ति तर्हि नीली इति भवति तस्य अ इति भवति अनन्तरं अन् प्रत्ययः अकारः तत्र यस्य इति च इति सूत्रेण ईकारलोपः यस्य इति च इति सूत्रेण ईकारलोपः नील अ नील नील अ नील सुप्रत्यये विसर्ग सुप्रत्यये अमादेशे पूर्वरूपे नीलम् इति भवति नीलम् नीली ओषधिविशेषः इति अस्ति नीली ओषधिविशेषः इति कुत्र मनोरमायां पश्यतु नीली नीली इति काचित् औषधविशेषः तर्हि तस्य तेन कस्य वर्णेन युक्तं भवति नील इति द्वितीयं वार्तिकम् तृतीयं वार्तिकमस्ति पीतात् कन् कन् प्रत्ययः विधीयते अणः अपवादः पीतं नाम हरितालकादिद्रव्यम् पीतं नाम किं वदति हरताल इति वदति खलु हरताल इत्युक्ते हरिद्रा इत्यादि हरिद्रा किं वदति भवन्तः हरितालिका इति किमपि अस्ति खलु भवतां किमपि अत्र हरितालिका व्रत वा किमपि अस्ति तथा हरितालिका इति किमपि वदति श्रुतमस्ति किमपि अस्तु तत्र तत्र मनोरमायाम् उक्तं पीतं हरितालिकादिद्रव्यम् इति अस्ति तत्र पश्यतु हरिद्रा इति तत्र पश्यतु पीतात् कन् अणु अपवादः पीतं हरितालिकादिद्रव्यम् हरिद्रामहेति अणु अपवादः सुरे विशेषः हरिद्रा प्रसिद्धा महाराजनन्नामर हरिद्रा भिन्नमस्ति हरिद्रा शब्दस्य भिन्नमस्ति हरितालिका इति अनन्तरं अस्तु एतस्य वयं पश्यामः पीतात् कन् पीतकम् इति अस्ति पीतकम् पीतेन रक्तम् इति पीतेन रक्तम् इत्यर्थे पीतेन रक्तम् इत्यर्थे पीतशब्दात् कन् प्रत्ययः पीतशब्दः पीतेन रक्तं वस्त्रं पीतकम् पीतेन रक्तं वस्त्रं पीतकम् पीतशब्दात् कन् प्रत्ययः
पीता कन् पीतशब्दात् कन् नकारस्य इत्संज्ञालोपः पीता क तर्हि पीतकम् इति रूपं भवति अग्रिमं किमस्ति हरिद्रा महारजनाभ्याम् अन्य हरिद्रा महारजनाभ्याम् अन्य अणु अपवादः महारजनं नाम रागद्रव्य विशेषः महारजनं नाम रागद्रव्य विशेषः कश्चन वर्ण वर्णान् वर्ण वर्ण वर्णविषयः राग रागद्रव्य वर्णद्रव्यमस्ति महारजनम् इति हरिद्रा इति हरिद्रा तर्हि तत्र एवमस्ति एतयोः द्वयोः एताभ्यां शब्दाभ्यां कः प्रत्ययः भवति तेन रक्तम् इत्यर्थे अन्य प्रत्ययः भवति इत्यर्थः अन्य प्रत्ययः भवति तर्हि किं रूपमस्ति हारिद्रं यदा हारिद्रं हरितया रक्तं वस्त्रं हरिद्रया रक्तं वस्त्रं है ना हरिद्रया अथवा वदति महारजनेन इति उभयमपि अस्ति हरिद्रा इति शब्दः हरिद्रा शब्दात् अन्य प्रत्ययः हरिद्रा अन्य ञकारस्य संज्ञालोपः हरिद्रा आ यस्येति च इति आकारलोपः हरिद्र आ आदिवृद्धि हारिद्र आ हारिद्र सुप्रत्ययमादेश पूर्वरूपे हारिद्रम् इति रूपं हारिद्रम् एवमेवम् अग्रिमं रूपमस्ति माहारजनम् इति अग्रिमम् उदाहरणं माहारजनम् महारजनेन तस्य वर्णः अस्ति कुसुमवर्णः इति उच्यते कुसुमवर्णः महारजनम् महारजन शब्दः महारजन शब्दात् सुप्रत्ययः महारजन शब्दः महारजन शब्दात् सुप्रत्ययः नहीं महारजन शब्दात् अन्य प्रत्ययः महारजन आ आदिवृद्धि महारजन आ महारजन आ अनन्तरं प्रक्रिया यथापूर्वं प्रक्रिया अस्तु इति रक्ताधिकारः अत्र रक्ताधिकारविषयः अत्र समाप्तः भवति रक्ताधिकारः एतावत्पर्यन्तम् अस्ति अग्रिमं सूत्रमस्ति नक्षत्रेण युक्तः कालः इति अग्रिमं सूत्रम् किमस्ति नक्षत्रेण युक्तः कालः इति नक्षत्रेण युक्तः कालः तत्र किं किम् अस्ति इति पश्यामः नक्षत्रेण युक्तः कालः इति पूर्वसूत्रात् तेन इति अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतेषां सर्वेषां तत्र अनुवृत्ति अस्ति एतेषां सर्वेषाम् अनुवृत्ति भवति नक्षत्रेण युक्तः कालः अण्प्रत्ययः विधीयते नक्षत्रविशेषवाची तत्र किमस्ति पश्यतु अस्मिन् अर्थे प्रथमोच्चारितात् नक्षत्रवाचकात् शब्दात् प्राग्दिव्यतीयाः प्रत्ययाः यथा यथं स्युः इत्यर्थः अस्मिन् अर्थे कस्मिन् अर्थे एतद् बहुत्र चलति अग्रे चलति एतद् अधिकारः
अग्रे चलति अर्थात् इतोपि अग्रे सूत्राणि सन्ति एतस्मिन् विषये अस्मिन् अर्थे कस्मिन् अर्थे नक्षत्रेण युक्तः कालः सर्वस्यापि कालस्य केनचित् नक्षत्रेण सह योगः अस्ति प्रतिदिनम् एकं नक्षत्रं भवति वयं वदामः जन्म नक्षत्रम् इत्यादिकं वदामः खलु तर्हि षष्टिकलात्मकः दिवसः 24 घण्टात्मकः षष्टिदण्डात्मकः इति षष्टिदण्डः इति पुरातनकाले एवं तस्य कल्पना षष्टिदण्डः पूर्णम् 360 डिग्री एकदिनं तर्हि षष्टिदण्डः भवति वयं तस्य किं वदामः इदानीं 24 घण्टा इति अस्माकं कल्पना आधुनिकी कल्पना 24 घण्टा इति पुरातनकल्पना इति षष्टिदण्डः इति एकदिनं नाम षष्टिदण्डः 60 षष्टिदण्डात्मककालं नाम एकं दिनं तस्य 30 इति दिनं भवति 30 इति रात्रं भवति तर्हि तस्य षष्टिदण्डात्मकदिनस्य षष्टिदण्डात्मकस्य किं भवति कालस्य किं भवति केनापि नक्षत्रेण सह योगः भवति प्रतिदिनं तु एकनक्षत्रं तु भवत्येव प्रतिदिनं भवति तत् 27 नक्षत्राणि तर्हि एकैकस्य नक्षत्रस्य एकैकेन दिनेन सह सम्बन्धः अस्ति तर्हि तद्दिनं तद् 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 पूर्णमहः तेन नक्षत्रेण किं भवति व्यवह्रियते तस्मात् नक्षत्रवाचकशब्दात् तदेव वदति अस्मिन् अर्थे प्रथमोच्चारितात् कस्मिन् अर्थे नक्षत्रेण युक्तः कालः अस्मिन् अर्थे प्रथमोच्चारितात् प्रथमं यस्य नक्षत्रस्य नाम वयम् उच्चारणं कुर्मः तस्मात् नक्षत्रवाचकात् शब्दात् प्रथमोच्चारितात् इत्युक्ते प्रथमोच्चारितात् नक्षत्रवाचकात् शब्दात् प्राग्दीव्यतीयाः प्रत्ययाः यथा यथं स्युः प्राग्दीव्यतीय प्रत्ययाः अर्थात् एते प्राग्दीव्यतीय तद्धित प्रत्ययाः यथा यथं समयानुसारं तत्सु कुत्र किं भवति इति अग्रे अग्रे वदन्ति नक्षत्रयुक्तः चन्द्रमा नक्षत्र शब्देन विवक्षितः नक्षत्रयुक्तः चन्द्रमा चन्द्रस्य नक्षत्राणां तु चन्द्रेण सह सम्बन्धः अस्ति कारणं चन्द्रः केन नक्षत्रेण युक्तः इति आधारेण तद् वदति नक्षत्रयुक्तः इति कारणं तारापति अस्ति चन्द्रः चन्द्रेण सह सर्वेषां नक्षत्राणां सम्बन्धः तर्हि ताराणां पतिः चन्द्रः इति वदति खलु ताराः चन्द्रस्य पत्न्यः ताराणां पतिः अस्ति चन्द्रः उडुपति इत्यादि उडु इति नक्षत्रम् इत्यर्थः सो तावदेव तदा वयं पश्यामः एवम् एकैक नक्षत्रवाचकशब्दात् एवं तस्य दिनम् इत्यर्थे तदा प्रयोगः भवति अस्तु तर्हि तत्र प्रथममस्ति पुष्येण युक्तम् इति पुष्यनक्षत्रं पुष्य इति नक्षत्रनामः पुष्यनक्षत्रं पुष्येण युक्तम् इत्युक्ते पुष्ययुक्तचन्द्रमसा युक्तम् इत्यर्थः पश्यतु पुष्ययुक्तचन्द्रमसा युक्तम् अहः अर्थात् चन्द्रः केन युक्तः पुष्येण तादृश पुष्ययुक्तचन्द्रमसा युक्तम् अहः पुष्यनक्षत्रेण युक्तः चन्द्रः तेन चन्द्रमसा युक्तम् अहः इति अस्ति तर्हि तत्र पश्यतु तत्र किमस्ति अहः इति अस्ति पुष्येण युक्तम् अहः दिनं तत्र किं भवति पुष्य इति शब्दः प्रातिपदिकं पुष्येण युक्तम् अहः इत्यर्थे पुष्य शब्दात् किं भवति अण् प्रत्ययः भवति पुष्य शब्दात् अण् प्रत्ययः
पुष्य शब्दाद् अण् प्रत्यये पुष्य अ आदिवृद्धि पौष्य अ तत्र पूर्वमेकं वार्तिकम् अस्माभिः पठितं स्यात् किं तिष्य पुष्ययोर्नक्षत्राणि यलोपः इति तदेकं वार्तिकमस्ति यलोपो वाच्यमिति तिष्य पुष्ययोर्नक्षत्र पठितं वा न वा आगतं वा न वा कुत्रचित् इति मन्ये समासप्रकरणे वा कुत्रापि वार्तिकम् आगतमस्ति सत्यं न समासप्रकरणे इति मन्ये तिष्य पुष्योर्नक्षत्राणि यलोप इति वाच्यम् इति अस्ति तेन यलोपः भवति तत्र पौष्य शब्दस्य यकारस्य लोपः भवति पौष्य शब्दास्य यकारस्य लोपः भवति तर्हि पौष इति भवति पौष पौष इति प्रातिपदिकं भवति पौषे प्रातिपदिके तस्मात् किं भवति सुप्रत्यये अमादेशे पूर्वरूपे पौषम् इति नपुंसकलिङ्गशब्दः अहः इति नपुंसकलिङ्गस्य विशेषणमस्ति एतत् तेन पौषम् अहः एवमेव पौषी रात्रिः पौषी रात्रिः रात्रि इति स्त्रीलिङ्गशब्दः भवति अहः इति नपुंसकलिङ्गशब्दः नपुंसकलिङ्गशब्दः इति कृत्वा तत्र पौषम् इति तत्र नपुंसकलिङ्गे प्रयोगः कृतः पुनः रात्रिविशेषणं भवति चेत् पुष्ययुक्ता रात्रि इत्यर्थः किं भवति पुष्येण युक्ता पुष्ययुक्ता पुष्ययुक्तश्चन्द्रमसायुक्तरात्रि पुष्ययुक्तश्चन्द्रमसायुक्ता रात्रि इति रात्रिविशेषणं पौषी पौषी इति तर्हि तत्र पौषशब्दः तु पूर्वं कृतः अस्ति तावत्पर्यन्तं तु समानमेव पौषशब्दात् ङीप् भवति कारणम् अत्र अण् प्रत्ययान्तः शब्दः अण् प्रत्ययान्तः शब्दः इति कृत्वा किं भवति टिट्ठाणन्द्वयस दग्नच् मात्रच् तयप् ठक् ठञ् कञ् कोरवः इति सूत्रेण किं भवति टिट्ठाणञ्सूत्रेण किं भवति ङीप् प्रत्ययः भवति ङीप् नगारपकारयोः लोपे किं भवति पौष इ पौष इ यस्य इति च इति अकारलोपः पौष इ पौषी इति रूपं भवति पौषी पौषी इति रूपं पौषी रात्रिः पुष्ययुक्ता रात्रिः इत्यर्थः यत्र कालस्य विशेषव्यवहारः नास्ति तत्र तु एतस्य प्रत्ययस्य लुप् लोपः भवति इति अस्ति अत्र पश्यतु पौषम् अहः तत्र कालस्य अवान्तरभेदः सूचितः अहः इति दिनम् इति सूचितमस्ति वयं वदामः अद्य इति अद्य इत्युक्ते तत्र अद्य दिनम् इति सूचनापि नास्ति रात्रि इति सूचनापि नास्ति अद्य इत्युक्ते सामान्यविवरणं टुडे तत्र कालस्य अवान्तरभेदः सूचितः नास्ति यत्र कालस्य षष्टिदण्डात्मकस्य कालस्य अवान्तरविशेषः न सूच्यते तत्र तस्मात् यद् यः तद्धितप्रत्ययः विहितः भवति तस्य किं भवति लुप् लोपः भवति तर्हि द्विधा कथं यत्र षष्टिदण्डात्मककालस्य अवान्तरभेदः सूचितः भवति तत्र तु प्रत्ययः भवति यदा पूर्वमिदानीम् अस्माभिः कृतं पौष्यम् अहः तत्र अहः सूचितः इति दिनं पौषी रात्रि रात्रि सूचिता अस्ति अर्थात् अवान्तरभेदः सूचितः अद्य इति शब्देन सह भवति चेत् अद्य पुष्यः किमर्थम् अद्य पुष्यः तत्र अवान्तरभेदः सूचितः न तदर्थं सूत्रमस्ति
लुप अविशेषे इति अग्रिमं सूत्रम्। लुप अविशेषे इति सूत्रम्। लुप अविशेषे इति सूत्रम् अहं पश्यामि। पूर्वेण विहितस्य लुप स्यात् षष्टिदण्डात्मककालस्य अवान्तरविशेषः चेत् न गम्यते इति। अर्थात् यत्र अवान्तरविशेषः न गम्यते चेत्, अर्थात् अवान्तरविशेषः न सूचितः चेत् किं भवति? तत्र पूर्वोक्त अण् प्रत्ययस्य पूर्वोक्त इत्युक्ते पूर्वोक्त अण् प्रत्ययस्य किं भवति? लुप् लोपः स्यात्। लुप् लोपः स्यात् इति अर्थः। यत्र अवान्तरभेदः षष्टिदण्डात्मकस्य कालस्य अवान्तरभेदः, अवान्तरभेदः इत्युक्ते दिनं रात्रि इति अवान्तरभेदः यदि न गम्यते, अर्थात् सूचितः नास्ति, यदि तत् न सूचितमस्ति तर्हि किं भवति? पूर्वोक्तप्रत्ययस्य किं भवति? लुप् लोपः भवति। तर्हि पुष्य इति पश्यतु। अद्य पुष्यः इति, अद्य पुष्यः इति, अद्य पुष्यः इत्यत्र किं जातं? वस्तुतः पुष्येण युक्तम् इत्यर्थे अण् प्रत्ययः अस्ति। तर्हि पौष इति भवितुमर्हति, परन्तु न भवति। किमर्थं? तत्र अण् प्रत्ययस्य लोपः भवति, लुप् लोपः भवति। अण् प्रत्ययस्य लुप् लोपः भवति चेत् तत्सम्बन्धी अन्यविषयाणामपि लोपः भवति। सो किं भवति? केवलं पुष्यः इत्येव रूपं भवति। तत्र पुष्यः सुप्रत्यय रूपे विसर्गे पुष्यः। पूर्वोक्त अण् प्रत्ययस्य किं भवति? नक्षत्रेण युक्तः कालः इति यः अण् प्रत्ययः उक्तः तस्य अण् प्रत्ययस्य लोपः भवति। अहमेवं पश्यामि। अद्य पुष्यः इति अत्र वयं तिष्ठामः।